विष्णो परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तच्छान्ति संवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णो परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तच्छान्ति संवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। श्रीमान् कृपाजलनिधे कृत सर्वलोक सर्वज्ञ शक्तनतवत्सल सर्वशेषिन्।